इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। बिहारराज्ये विधानसभा निर्वाचनस्य मतगणना श्वः प्रातः 8:00 समारप्स्यते। अनेन प्रत्याशिनां निर्वाचनभाग्यं निर्धारितं भविष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य बोत्सवाना नगरे भारतीय समुदायस्य सदस्यान् सम्बोधितवती। राष्ट्रपतिः दिल्ल्यां सद्य एव आतङ्कवाद आक्रमणे मृतकानां परिवाराय मित्रेभ्यश्च स्वीय संवेदनां प्रकटितवती। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् निर्यातकाणां ऋण गारंटी योजना वैश्विक प्रतिस्पर्धां प्रवर्ध्य व्यापार सञ्चालनं सरलीकरिष्यति। पाकिस्तानस्य अधिकारिभिः क्वेटा चमनस्थलैः सह बलूचिस्तानस्य कतिचित् जनपदेषु दिनत्रयं यावत् दूरभाषान्तर्जालीयसेवाः निलम्बिताः। अपि च भारतीय लक्ष्यभेदकैः ढाकानगरे आयोजितायां 24तमायाम् एशियाई लक्ष्यभेद प्रतिस्पर्धायाम् उत्कृष्टप्रदर्शनेन सह 2 स्वर्णपदके 1 रजतपदकं च विजितम्। अथ वार्ताः विशदीकृत्य। बिहारराज्ये विधानसभा निर्वाचनस्य मतगणना श्वः प्रातः 8:00 समारप्स्यते। बिहारराज्यस्य 38 जनपदानां 46 मतगणनाकेन्द्रेषु मतानां गणनं भविष्यति। विधानसभायाः 43,200 निर्वाचनक्षेत्राणां कृते 2 चरणयोः निर्वाचनम् अभवत्। इलेक्ट्रॉनिक मतदानयन्त्रेषु यत्र सर्वेषां 16,600 प्रत्याशिनां निर्वाचनभाग्यं निहितमस्ति, तानि यन्त्राणि कठोरसुरक्षायाः मध्ये सशक्तप्रकोष्ठेषु स्थापितानि सन्ति। आकाशवाण्या सह वार्तालापं कुर्वन् बिहारस्य मुख्यनिर्वाचनाधिकारी विनोद सिंह गुंजियालः अवदत् यत् मतदाने उपयोजितानि ईवीएम यन्त्राणि वीवीपीएटी यन्त्राणि च त्रिस्तरीयसुरक्षाव्यवस्थायाः अन्तर्गतं सशक्तकक्षेषु स्थापितानि सन्ति। सर्वेषु गणनाकेन्द्रेषु विस्तृतसुरक्षाव्यवस्था प्रकल्पितास्ति। समुचितसुरक्षायै केन्द्रीय सशस्त्र आरक्षकबलानां राज्य आरक्षकबलानां च नियोजनमपि कृतमस्ति। श्री गुंजियालः प्रोक्तवान् यत् विधानसभा क्षेत्रेषु निर्वाचनार्थं नियुक्ताः पर्यवेक्षकाः अपि गणनाप्रक्रियायाः निरीक्षणार्थं गणनाकेन्द्रेषु उपस्थिताः भविष्यन्ति इति। टोटल हमारे 46 काउंटिंग सेंटर्स हैं, जहां बिहार के सभी 243 विधानसभा क्षेत्रों के लिए मतों की गणना की जाएगी। काउंटिंग सेंटर्स सीसीटीवी वीडियोग्राफी से फुली कवर्ड हैं और कल 8 बजे से मतगणना का प्रारंभ शुरू हो जाएगा और उसके बाद मोस्ट प्रॉब्ली 9 सवा 9 से हम लोग रुझान आने शुरू हो जाएंगे और जब तक कंप्लीट नहीं होगा तो चलता रहेगा। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य बोत्सवाना नगरे भारतीय समुदायस्य सदस्यान् सम्बोधितवती। राष्ट्रपतिः दिल्ल्यां सद्य एव आतङ्कवाद आक्रमणे मृतकानां परिवाराय मित्रेभ्यश्च स्वीय संवेदनां प्रकटितवती। अत्रावसरे आक्रमणे मृत्युम् उपगतानां स्मृतौ 1 निमिषं मौनमपि आचरितम्। सा प्रोक्तवती यत् भारतीयप्रवासिनः 2 देशयोः मध्ये मित्रतायाः जीवन्तसेतवः सन्ति। सहैव बोत्सवाना देशे 10,000 भारतीयानां समुदायस्य देशस्य आर्थिकवृद्धये तेषां योगदानस्य प्रशंसाम् अपि अकरोत्। राष्ट्रपतिः अवदत् यत् भारतं 47,200 विकसितभारतं भवितुं प्रयत्नशीलः अस्ति, तथा च प्रवासिनः अपि अस्याः विकासयात्रायाः अभिन्नभागाः सन्ति। सा अवदत् यत् तेषाम् उपलब्धयः भारतस्य गौरवम् अस्ति। तेषां साफल्येन भारतस्य गौरवः वर्धते। सा भारतबोत्सवाना सम्बन्धेषु योगदानम् अनुवर्तयितुं समुदायम् अपि सम्प्रार्थयत्। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् निर्यातकाणां ऋण गारंटी योजना वैश्विक प्रतिस्पर्धां प्रवर्ध्य व्यापार सञ्चालनं सरलीकरिष्यति। सामाजिक सञ्जालीय सन्देशे श्रीमोदिना केन्द्रीय मन्त्रिमण्डलस्य निर्णायकानां प्रशंसा कृता। तेन प्रोक्तं यत् निर्यात प्रवर्धन अभियानं तावत् निर्यात स्पर्धात्मकतां समीकरिष्यति। एमएसएमई इत्येतत् प्रथमतया निर्यातकर्तॄणां श्रमप्रधानक्षेत्राणां च साहाय्यं करिष्यति इति। श्रीमोदी प्रोक्तवान् यत्
EPM प्रमुखान् हितधारकान् एकीकृत्य तादृशस्य तन्त्रस्य निर्माणं करोति यत्तु परिणामाधारितं प्रभावयुतं च भवेत्। प्रधानमन्त्री अग्रे अकथयत् यत् केन्द्रीयमन्त्रिमण्डलस्य महत्त्वपूर्णानां खनिजानां मुख्यमानानां युक्तियुक्तनिर्णयेन स्थिरता स्वावलम्बनं च प्रवर्धयिष्यते। तेन प्रोदीरितं यत् अनेन पदक्रमेण आपूर्तिशृङ्खलाः सुदृढी भविष्यन्ति, सहैव नूतनवृत्त्यवसराश्च निर्मिताः भविष्यन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चुलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी नवम्बर मासस्य 19 दिनाङ्के तमिलनाडुराज्यस्य कोयम्बटूरनगरस्य यात्रायै गमिष्यति। अत्रावसरे सः तमिलनाडुराज्यस्य कृषकसङ्घैः आयोजिते दक्षिणभारतप्राकृतिककृषिशिखरसम्मेलनं सम्बोधयिष्यति। प्रधानमन्त्री दक्षिणराज्येभ्यः आगतैः जैविककृषिविशेषज्ञैः 50 वैज्ञानिकैः सह अपि संवादं साधयिष्यति। अस्मिन् शिखरसम्मेलने व्यापकप्राकृतिककृषिकार्याय नीतयः निर्मास्यन्ते। अवसरेऽस्मिन् 300 पण्यकेन्द्रैः संवलिता प्रदर्शनी, प्रख्यातवैज्ञानिकानां नीतिनिर्मातॄणां च संवादसत्राणि, सजवप्रदर्शनानि, युवकानां महिलानां च सहभागिताश्च अस्य आयोजनस्य केन्द्रबिन्दवः भविष्यन्ति। कार्यक्रमस्तावत् भारतीयप्राकृतिककृषिधान्यं सहैव परम्पराकृषिविकासयोजना इत्यादिभिः राष्ट्रियोपक्रमैः सञ्चाल्यते। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य चीतापरियोजनायाः अन्तर्गतं भारते स्थानान्तरणार्थं बोत्सवानादेशेन चित्रव्याघ्राणां प्रतीकात्मकहस्तान्तरणम् अपश्यत्। बोत्सवानादेशस्य राष्ट्रपतिः डूमा बोको इत्येषः अपि अस्मिन् कार्यक्रमे उपस्थितः आसीत्। गृहीताः व्याघ्राः मूलरूपेण घाञ्जी प्रदेशस्य आसन्, ये भारत-बोत्सवानादेशयोः विशेषज्ञैः सहकार्येण मोकोलोडी अभयारण्ये स्थिते सङ्गरोधकेन्द्रे विमोचिताः। बोत्सवानादेशः भारते व्याघ्रजनसङ्ख्यायाः पुनरुत्थानाय 8 व्याघ्राणां दानं करिष्यति। व्याघ्रपरियोजना एका अद्वितीयोपक्रमः अस्ति, यस्योद्देश्यं व्याघ्राणां दशकेभ्यः विलुप्ततायाः अनन्तरं पुनः भारतं प्रति आनयनम् इत्यस्ति। 2020 सितम्बर मासे नामीबिया देशात् 8 व्याघ्राः कुनो राष्ट्रिय उद्याने संस्थानान्तरिताः। एतावता भारतं प्रति प्रेषिताः व्याघ्राः तेषां नूतनपरिवेशे सम्यक् प्रकारेण सम्पृक्ताः सन्ति। पाकिस्तानस्य अधिकारिभिः क्वेटाचमनस्थलैः सह बलूचिस्तानस्य कतिचित् जनपदेषु दिनत्रयं यावत् दूरभाषान्तर्जालीयसेवाः निलम्बिताः। बलूचिस्तानस्य निवासिनां सञ्चारः, व्यावसायिकक्रियाकलापाः, दैनन्दिनजीवनं च अनेन बाधितम् अभवत्। भारत ऋतुविभागेन अद्य केरलमाहयोः पृथक् स्थानेषु अतिवृष्टिः भविष्यति इति पूर्वानुमानितम्। छत्तीसगढ़राज्ये, पूर्वराजस्थाने, मध्यप्रदेशे च तीव्रशैत्यतरङ्गस्य स्थितिः भविष्यति इत्यपि पूर्वानुमानं प्रख्यापितम्। अत्रान्तरे दिल्लीसीम्नः क्षेत्रेषु वायुः गभीर इति वर्गे एव वर्तते। केन्द्रीयप्रदूषणनियन्त्रणमण्डलस्य अनुसारम् अद्यापराह्णे 1 अस्य प्रदेशस्य वायुगुणवत्तासूचकाङ्कः 3+400 इति समङ्कितः। दिल्ली मेट्रो रेल निगमेन कथितं यत् सुरक्षाकारणात् लालकिला मेट्रोस्थानकम् अग्रिमसूचनापर्यन्तं पिहितं भविष्यति। सामाजिकसञ्जालीयसन्देशे संसूचितं यत् अन्यानि सर्वाणि केन्द्राणि सामान्यरूपेण कार्यं कुर्वन्ति इति। भारतीयलक्ष्यभेदकैः ढाकानगरे आयोजितायां 24तमायाम् एशियाई लक्ष्यभेदप्रतिस्पर्धायाम् उत्कृष्टप्रदर्शनेन सह 2 पदके 1 रजतपदकं विजितम्। भारतीयलक्ष्यभेदसङ्घस्य आधिकारिक ट्विटर माध्यमेन प्रदत्तसूचनानुसारं दीपशिखा, ज्योतिसुरेखा वेन्नं, पृथिका प्रदीप च इत्येतासां कम्पाउण्ड् महिलादलेन एकस्मिन् रोमहर्षके अन्त्यचक्रे कोरियादेशः पराजित्य स्वर्णपदकं विजितम्। इति वार्ताः।